श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं त्रयस्त्रिंशः सर्गः। नेदं रामस्य शिरः, स तु सुखं जीवति, शीघ्रमेव त्वां पश्यति। मा बैषीरिति सरमा सीतां सभाश्वासयत्। सीतां तु मोहितां दृष्ट्वा सरमा नाम राक्षसी आससा दाथ मयि देहीं प्रियां प्रणयिनी सखी। मोहितां राक्षसेन्द्रेण सीतां परमदुःखिताम् आश्वासयामास तदा सरमा मृदुभाषिणी। सा हि तत्र कृता मित्रम् सीतया रक्ष्यमाणया। रक्षन्ति रावणादिष्टा सानुक्रोशा दृढव्रता। साददर्श सखी सीतां सरमा नष्टचेतनाम्। उपावृत्योतितां ध्वस्तां वडवामिव पांसुषु। तां समाश्वासयामास सखी स्नेहेन सुव्रतां। समाश्वसि हि वै देही मा भूते मनसो व्यथा। उक्तात यद्रावणेन त्वं प्रत्युक्तश्च स्वयं त्वया। सखी स्नेहेन तद्भीरु मया सर्वं प्रतिश्रुतम्। लीनया गहने शून्ये भयमुत्सूज्य रावणात् तव हेतोर्विशालाक्षि न हि मे रावणात् भयम्। ससम्भ्रान्तश्च निष्क्रान्तो यत्कृते राक्षसेश्वरः तत्र मे विदितं सर्वम् अभिनिष्क्रम्य मैथिली। न शक्यं सौप्तिकं कर्तुं रामस्य विदितात्मनः। वदश्य पुरुषव्याघ्रे तस्मिन्नैवोपपद्यते। न त्वेवं वानरा हन्तुं शक्याः पादपयोधिनः। सुरो देवर्षभेन नेव रामेण हि सुरक्षिताः। दीर्घवृत्तभुज श्रीमान् महोरस्कः प्रतापवान्। दन्वी सन्नहनोपेतो धर्मात्मा भुवि विश्रुतः। विक्रान्तो रक्षिता नित्यम् आत्मनश्च परस्य च। लक्ष्मणेन सह भ्रात्रा कुलिनी नयशास्त्रवित्। हन्ता परमबलौ पलौगानाम् अचिन्त्यबलमो पौरुषः। न हतो राघवः श्रीमान् सीते शत्रुनिबर्हणः। अयुक्तबुद्धिकृत्येन सर्वभूतविरोधिना इव प्रयुक्ता रौद्रेण माया विना त्वयि। शोकस्ते विगतः सर्वकल्याणाम् त्वामुपस्थितं। ध्रुवं त्वां भजते लक्ष्मी प्रियं ते भवति शृणु। उत्तीर्य सागरं रामः सह वानरसेनया। सन्निविष्ट समुद्रस्य तीरमासाद्य दक्षिणं। दृष्टो मे परिपूर्णार्थः काकुस्थसह लक्ष्मणः। सहितै सागरान्तस्तैर्बलैस्तिष्ठति रक्षितः। अनेन प्रेषिता ये च राक्षसा लघुविक्रमाः। राघवस्तीर्णा इत्येवं प्रवृत्तैस्तैरिहाहृता। सा तां श्रुत्वा विशालाक्षी प्रवृत्तिं राक्षसाधिपः। एष मन्त्रयते सर्वैः सचिवैः सह रावणः। इति ब्रुवाणा सरमा राक्षसी सीतया सह। सर्वोद्योगेन सैन्यानां शब्दं शुश्राव भैरवम्। दण्डनिर्घातवादिन्या श्रुत्वा भैर्या महास्वनम्। उवाच सरमा सीतामिदं मधुरभाषिणी। सन्नाह जननी ह्येषा भैरवा भीरुबेरिका। भेरीनादं च गम्भीरं शृणु गोतोयत निःस्वनम्। कल्प्यन्ते मत्तमादङ्गा युज्यन्ते रथवाजिनः। दृश्यन्ते तुरगा गुरूडाः प्रासहस्ता सहस्रशः। तत्र तत्र च सन्नद्धा सम्पतन्ति सहस्रशः। अपूर्यन्ते राजमार्गा सैन्यैर्
अद्भुतदर्शनः दर्शनैः वेगवद्भिर्नदद्भिश्च ते ते तोयै तोयै तोयौ गौरिव तोय तोयौ गैरिव सागरः वेगवद्भिर्नदद्भिश्च तोयौ गैरिव सागरः शस्त्राणां च प्रसन्नानां चर्मणां वर्मणां तथा रतवाजि गजानां च राक्षसेन्द्रानुयायिनां सम्भ्रमो राक्षसामेष हृषितानां तरस्विनां प्रभो विसृजतां पश्य नानावर्णसमुत्थिताम् वनं निर्दहतो धर्मे यथारूपं विभाव धर्मे यथारूपं विभावसोः घण्टानां शृणु निर्घोषं रथानां शृणु निःस्वनं हयानां हेषमानानां शृणु तूर्यध्वनिं यथा उद्यताद्युत हस्तानां राक्षसेन्द्रानुयायिनां सम्भ्रमो राक्षसामेष तुमुलं लोमहर्षणं श्रीस्त्वां भजति शोकग्नि राक्षसां भयमागतं रामकमलपत्राक्षो दैत्यानामिव वासवः अवजित्यजितक्रोध तमचिन्त्य पराक्रमः रावणं समरे हत्वा भर्तात्वाधिगमिष्यति विक्रमिष्यति त्रक्षस्तु भर्ता ते सह लक्ष्मणः यथा शत्रुषु शत्रुघ्नो विष्णुना सह वासवः आगतस्य हि रामस्य क्षिप्र मङ्गागतं सतीम् अहं द्रक्ष्यामि सिद्धार्थां त्वां शत्रौ विनिपातिते अस्त्राण्यानद्धजानी त्वं वर्तयिष्यसि जानकी समागम्य परिष्वक्ता तस्योरसि महोरसः अचिरान् मोक्ष्यते सीते देवी ते जघनं गताम् धृतमेकां बहून् मासान् वेणीं रामो महाबलः तस्य दृष्ट्वा मुखं देवी पूर्णचन्द्रमिवोदितं मोक्षयते मोक्षय मोक्ष्यसे शोकजं वारि निर्मोकमिव पन्नगी रावणं समरे हत्वा न विरादेव मैथिली त्वया समग्रः प्रियया सुकारो लप्स्यते सुखं सभाजिता त्वं रामेण मोदिष्यसि महात्मना सुवर्षेण समायुक्ता यथा सस्येन मेदिनी गिरिवरमभितो विवर्तमानो हय इव मण्डलमाशु यः करोति तमीह शरणम् अभ्युपैः दिवि दिवसकरं प्रथमो प्रभदो ह्य प्रभगो ह्ययं प्रजानां गिरिवरमभितो विवर्तमानो हयैव मण्डलमाशु यः करोति तमिह शरणमभ्युपैः दिवि दिवसकरं प्रभगो ह्ययं प्रजानाम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे त्रयस्त्रिंशः सर्गः।